राम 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 सर्वेभ्यः सुप्रभातम्। गतवर्गे वयम् अन्वयक्रमे पञ्चमषष्ठपाठयोः श्लोकान् दृष्टवन्तः। अस्मिन् वर्गे सप्तम अष्टम नवम पाठानां श्लोकान् तथा शब्दरूपाणि च पठामः। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। आदौ कण्ठपाठः, तत्र शब्दरूपाणि पश्यामः। हस्तम् उत्तोलयन्तु। वेङ्कटरमण महोदय। राम राम भगिनी, राम नमस्कार। राम। पाठयामि, अनुवदतु। हाँ। दकारान्तः पुल्लिङ्गः सुहृद् शब्दः, दकारान्त पुंलिङ्गः सुहृत् शब्दः, सुहृत् सुहृदौ सुहृदः, सुकृत् सुकृतो सुकृतः, हे सुहृत् हे सुहृदौ हे सुहृदः, हे सुकृत् हे सुकृतौ हे सुकृतः, सुहृदं सुहृदौ सुहृदः, सुकृतं सुकृतौ सुकृतः, सुहृदा सुहृद्भ्यां सुहृद्भिः, सुकृतां सुकृत् सुकृता सुकृद्भ्यां सुकृद्भिः, सुहृदे सुहृद्भ्यां सुहृद्भ्यः, सुकृते सुकृद्भ्यां सुकृद्भ्यः, सुहृदः सुहृद्भ्यां सुहृद्भ्यः, सुकृतः सुकृद्भ्यां सुकृतः, सुहृदः सुहृदोः सुहृदाम्, सुकृतः सुकृतोः सुकृताम्, सुहृदि सुहृदोः सुहृत्सु। सुकृति सुकृतोः सुकृत्सु। धन्यवादः महोदय। धन्यवादः राम भगिनी। सुहृत् नाम मित्रम् इति अर्थः। एवमेव दिविषद्, शास्त्रविद्, तमोनुद् इत्यादि शब्दाः अपि भवन्ति। दिविषद् इत्युक्ते देवः इति अर्थः। शास्त्रवित्, यः शास्त्रं जानाति सः शास्त्रविद्। तमोनुद् इत्यत्र अग्निः, सूर्यः, एवमेव अग्निः, सूर्यः, चन्द्रमाः, चन्द्रः इत्यपि अर्थः भवति। एवम् एतेषां शब्दानामपि एवमेव सुहृद् शब्दवत् रूपाणि भवन्ति। श्रीलता भगिनी। नमस्ते। नमस्ते। नकारान्तः पुल्लिङ्गः आत्मन् शब्दः, नकारान्तः पुल्लिङ्गः आत्मन् शब्दः, आत्मा आत्मानौ आत्मानः, आत्मा आत्मानौ आत्मानः, हे आत्मन् हे आत्मानौ हे आत्मानः, हे आत्मन् हे आत्मानौ हे आत्मानः, आत्मानौ आत्मानौ आत्मनः, आत्मानम् आत्मानौ आत्मानः, आत्मनः, आत्मना आत्मभ्याम् आत्मभिः, आत्मना आत्मभ्याम् आत्मभिः, आत्मने आत्मभ्याम् आत्मभ्यः, आत्मने आत्मभ्याम् आत्मभ्यः, आत्मनः आत्मभ्याम् आत्मभ्यः, आत्मनः आत्मभ्याम् आत्मभ्यः,
आत्मनः आत्मनोः आत्मनाम् आत्मनः आत्मनोः आत्मनाम् आत्मनि आत्मनोः आत्मसु आत्मनि आत्मनोः आत्मसु. धन्यवादः I have a doubt, can I? हाँ Previous shabda, you have pronounced ra first and then ha. सुहृत् Yeah. हाँ It is surhut or suhrut, ma'am. सु हकारः ऋकारः First सुहृत् ha comes and then ra comes. आम् Okay. Thank you, ma'am. अस्तु धन्यवादः एवमेव आत्मन् शब्दवत् ब्रह्मन् यज्वन् सुपर्वन् अध्वन् इत्यादयः शब्दाः अपि भवन्ति ब्रह्मन् अत्र परं ब्रह्म ब्रह्मा ब्रह्माणौ ब्रह्माणः इति भवति एवमेव यज्वन् इत्युक्ते यः यागं करोति सः यज्वन् सुपर्वन् इत्ये देवः इत्यपि उच्यते तत्र अन्यशब्दाः अपि भवन्ति सुपर्वन् इत्यनेन अध्वन् इत्युक्ते मार्गः अग्रे स्वर्णा भगिनी राम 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 भगिनी क्षम्यतां गुणिन् शब्दः नकारान्तः पुल्लिङ्गः गुणिन् शब्दः नकारान्तः पुल्लिङ्गः गुणिन् शब्दः गुणी गुणिनौ गुणिनः गुणी गुणिनौ गुणिनः हे गुणिन् हे गुणिनौ हे गुणिनः हे गुणिन् हे गुणिनौ हे गुणिनः गुणिनं गुणिनौ गुणिनः गुणिनं गुणिनौ गुणिनः गुणिना गुणिभ्यां गुणिभिः गुणिना गुणिभ्यां गुणिभिः गुणिने गुणिभ्यां गुणिभ्यः गुणिने गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिनोः गुणिनाम् गुणिनः गुणिनोः गुणिनाम् गुणिनि गुणिनोः गुणिषु गुणिनि गुणिनोः गुणिषु. धन्यवादः भगिनी धन्यवादः. एवमेव करिन् शशिन् धनिन् इत्यादयः शब्दाः भवन्ति करिन् इत्युक्ते हस्तिः गजः इति अर्थः धनिन् यः धनी यः धनवान् अस्ति सः धनी शशि चन्द्रः एवम् अद्य त्रयाणां शब्दानां रूपाणि ज्ञातवन्तः इदानीम् अन्वयक्रमं पश्यामः तत्र सप्तम अष्टम नवम पाठानाम् अन्वयक्रमः तत्र आदौ कथा कियत् समाप्ता इति आदौ वाल्मीकेः प्रश्नः तदर्थं नारदस्य उत्तरं भवति तत्र रामस्य वर्णनम् आरम्भं करोति ततः किं भवति दशरथः रामस्य पट्टाभिषेकं कर्तुम् इच्छति तदा कैकेयी स्वस्य वरं संस्मृत्य पृच्छति रामस्य वनवासः भवतु भरतस्य अभिषेचनं भवतु इति तदानीं दशरथः बहु खिन्नः भवति परन्तु पितुः वाक्यपरिपालनाय रामः वनं गच्छति काभ्यां सह गच्छति सीतालक्ष्मणाभ्यां सह गच्छति वस्तुतः ताौ उभावपि रामम् अनुसरतः ततः किं ज्ञातम् अस्माभिः रामः यावत् दूरं गतवान् तावत् दूरम् अयोध्यातः बहु दूरं पुरजनाः दशरथः एवं रामम् अनुसृतवन्तः ततः गङ्गानदीं यदा प्राप्नुवन्ति गङ्गानदीं प्राप्य सूतं यः सूतरूपेण आगतः सुमन्त्रः तम् इतः परं भवतः अपेक्षा नास्ति गच्छतु इति प्रेषयति तत्र किमर्थं तथा प्रेषयति अग्रे गुहं तत्र प्राप्नोति शृङ्गवेरपुरे गुहं प्राप्नोति
सः गुहः राम लक्ष्मण सीता एतान् सर्वान् अपि स्वनौकायां तत्र तान् नदीः तरणं कारयति ततः चित्रकूटं प्राप्नुवन्ति चित्रकूटं सम्प्राप्य तत्र सुखेन वसन्तः भवन्ति एतां वार्तां श्रुत्वा तत्र खिन्नः पुनः राममेव संस्मरन् दशरथः मरणं प्राप्नोति राज्यस्य किं संरक्षणार्थं वसिष्ठादयः भरतं तत्र राज्यभारे योजयितुम् इच्छन्ति परन्तु भरतः निराकृत्य सः किं करोति इति अस्मिन् श्लोके उक्तमस्ति स जगाम वनं वीरः रामपादप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् अत्र अस्मिन् श्लोके तत्र सन्दर्भः श्लोकद्वये अस्ति इति कृत्वा श्लोकद्वयं युगपत् दत्तमस्ति अमृता भगिनी अस्य श्लोकस्य पदविभागं करोतु नमस्ते भगिनी नमस्ते सः जहाम वनं वीरः रामपादप्रसादकः गत्वा तु सः महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं राममार्याभावपुरस्कृतः त्वम् एव राजा धर्मज्ञ इति रामं वच अब्रवीत् अस्तु धन्यवादः भगिनी धन्यवादः अत्र किं तत्र समस्तपदानि अपि सन्ति सः जगाम वनं वीरः रामपादप्रसादकः गत्वा तु सः महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः त्वम् एव राजा धर्मज्ञः इति रामं वचः अब्रवीत् अत्र वचोब्रवीत् इत्यत्र वचः अब्रवीत् इति विभागः करणीयः अत्र तु इति अव्ययम् अस्ति तु इति अव्ययं त्वमेव सन्धिः अस्ति अतः विभागः करणीयः त्वम् एव अत्र महात्मानम् इत्यत्रापि महा आत्मानम् इत्यपि तत्र सन्धिः भवति अत्र विशेषणरूपेण अस्ति इति कृत्वा महात्मा इति विशेषणम् अतः सम्पूर्णं स्वीकृतं महात्मानम् इति अग्रे अन्वयं पश्यामः एना भगिनी नमस्ते नमस्ते जगाम क्रियापदम लिट् लकार कः जगाम सः जगाम ओके 1 मिनिट भगिनी सो अत्र क्रियापदत्रयम् अस्ति जगाम अयाचत् अब्रवीत् इति क्रियापदत्रयम् अस्ति वयं क्रमेण एकैकं क्रियापदं पश्यामः फर्स्ट वी विल टेक जगाम सो जगाम कः जगाम सः जगाम सः जगाम कीदृशः सः वीरः वीरः सम्यक् पुनः कीदृशः रामपादप्रसादकः रामपादप्रसादकः सम्यक् कुत्र जगाम वनं जगाम वनं जगाम
Now we will take the second verb ayachat. Ayachat. Kaha ayachat? Ayachat meaning was Yachanam kritavan is also there, but Okay. here Bharata requests Rama. request. हाँ. Okay. Kaha ayachat. Kaha ayachat. Who asked? Yes. Raja. Bharatah. So here saha Where is saha ayachat. सम्यक्. कीदृशः सः? कीदृशः? भ्रातरं राम मार्य भाव पुरस्कृतः. आर्य भाव पुरस्कृतः. आर्य भाव पुरस्कृतः. धन्यवादः भगिनी. धन्यवादः. So first we will see the first क्रियापदा will see. अत्र त्रीणि क्रियापदानि सन्ति अस्मिन् श्लोके. जगाम, अयाचत्, पुनः अब्रवीत् इति. तत्र क्रमेण एकैकस्यापि किं लिङ्क् वर्तते. अतः कथम् इति पश्यामः. जगाम. कः जगाम? भरतः जगाम, वनं जगाम. अत्र भरतस्य विशेषणं किम् अस्ति? वीरः, रामपादप्रसादकः, पराक्रमी अस्ति भरतः. रामपादप्रसादकः. सदा सः किं? रामस्य सेवां कर्तुम् इच्छति सः. अतः रामपादप्रसादकः भरतः वनं जगाम. तर्हि वनं गत्वा किं करोति इति प्रश्नः भवति. वाट् डिड् ही डू? किं करोति अथवा किं कृतवान् इति प्रश्नः भवति. तदानीम् अयाचत् इति क्रियापदं स्वीकरणीयम्. अयाचत्. कः अयाचत्? सः. भरतः एव वनं गतवान् खलु, अतः सः अयाचत्. सः भरतः अयाचत्. कीदृशः सः भरतः? पुनः अत्र आर्यभावपुरस्कृतः इति अत्र अस्मिन् वाक्ये भरतस्य विशेषणम् आर्यभावपुरस्कृतः. तत्र सर्वविधगुणान्वितः सः. कथं? विनयः अस्ति. पुनः वसिष्ठादयः तं राज्यभारं करोतु इति उक्तवन्तः. तथापि सः मह्यं मास्तु, राज्यं मास्तु इत्यादि तत्र तस्य गुणः कीदृशः इति ज्ञायते. अतः सद्गुणसम्पन्नः इति. अग्रे सुब्रह्मण्यन् महोदय. राम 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 भगिनी. राम राम राम. कम अयाचत? भ्रातरम अयाचत. भ्रातरम अयाचत. सम्यक्. कीदृशं रामं? धर्मज्ञ रामं. धर्मज्ञ इति अस्ति. धर्मज्ञ रामम्. अस्तु. न, धर्मज्ञं रामं. तत्र अन्यत् किमपि अस्ति वा? पश्यतु. द्वितीय श्लोके द्वितीया पङ्क्तिः. तं रामं त्वमेव राजा धर्मज्ञ इति. फर्स्ट श्लोक सेकेंड लाइन. महात्मानं रामं. सम्यक्. महात्मानं रामं. पुनः कीदृशं? सत्यपराक्रमं रामं. सम्यक्. सत्यपराक्रमं रामं. किं कृत्वा अयाचत्? रामं अयाचत् भ्रातरं. राममार्य भावपुरस् किं कृत्वा. when we use kim कृत्वा question, whenever there is tva pratyaya form is there, then we use kim कृत्वा. So here गत्वा. सम्यक्. गत्वा अयाचत्. गत्वा किम् अकरोत्?
गत्वा third verb we have to take here. गत्वा Last word. Abravit. अब्रवीत् Abravit. Kaha abravit? Astu. Kim iti abravit? Adau tatpur. वचः अब्रवीत् वचम् अब्रवीत् Vachaha. Kidrisham vachanam abravit saha. Last sentence, last line. Tvameva त्वमेव राजा धर्मज्ञ धर्मज्ञ इति वचः अब्रवीत् इति वचः अब्रवीत् अस्तु धर्मज्ञ त्वमेव राजा असि इति वचनम् अब्रवीत् कम् अब्रवीत् रामम् अब्रवीत् अस्तु धन्यवादः महोदय धन्यवादः भगिनी अत्र किं भवति आदौ अयाचत् इति अस्ति अयाचत् कम् अयाचत् तत्र भरतः अयाचत् इति पूर्वं ज्ञातं कम् अयाचत् भ्रातरं रामम् अयाचत् भ्राता कः रामः रामम् अयाचत् कीदृशः अस्ति रामः कीदृशं रामम् अयाचत् महात्मानं श्रेष्ठः अस्ति पुनः सत्यपराक्रमं सः यत् कार्यं करोति तत्र यत् कार्यम् आरम्भं करोति तत्र उद्देश्यं पुनः गोल् सः तत् प्राप्नोति अतः सत्यपराक्रमं रामम् अयाचत् इति किं कृत्वा अयाचत् गत्वा इति अस्ति गत्वा कुत्र गत्वा इत्यपि प्रश्नः भवति तत्र पूर्वं चित्रकूटं गतवान् इति अस्ति अतः तत्र अन्वयः गत्वा इत्यत्र रामः यत्र आसीत् तत् स्थानं तत् प्रदेशं गत्वा इति गत्वा इत्यत्र चित्रकूटं गत्वा इति तत्र अन्वयः गच्छति गत्वा किं करोति किम् अकरोत् इति चेत् अब्रवीत् वदति किम् इति अवदत् तत्र इति वचः अब्रवीत् इति अस्ति किं वचः अब्रवीत् हे भ्रातरं वदति धर्मज्ञ त्वम् एव राजा असि भवानेव राजा अस्ति अतः इति वचनम् अब्रवीत् इति वचनम् अब्रवीत् त्वम् एव राजा असि अत्र असि is adhyahara wherever the kriya pada is missed in the shloka or the words which are missed in the shloka those are called adhyahara so here asi is adhyahara raja asi why we are using asi here tvam किम् अस्ति त्वम् इति अस्ति मध्यमपुरुषे असि इति भवति त्वं युवां यूयम् इति यदा भवति तदानीं मध्यमपुरुषप्रयोगः भवति अतः त्वम् एव राजा असि इति वचः अब्रवीत् कः अब्रवीत् सः भरतः अब्रवीत् कम् अब्रवीत् रामम् अब्रवीत् इति एवं अन्वयार्थः भवति सम्पूर्णम् अन्वयम् एकवारं पश्यामः तत्र क्रियापदत्रयम् अस्ति इति उक्तं तेन क्रमेण एव वयम् अन्वयं पश्यामः रामपादप्रसादकः वीरः सः वनं जगाम so if you observe here the all three रामपादप्रसादकः वीरः सः these are all in prathama vibhakti and vanam dvitiya vibhakti jagama is kriyapada agre aryabhava puraskritah saha refers to bharata saha gatva tu parakramam mahatmanam bhrataram ramam
अयाचत्। अत्र लघु रूपेण वाक्यं वदामः चेत् सः रामम् अयाचत् इति भवति। तत्र आर्यभावपुरस्कृतः इति सः इत्यस्य भरतस्य विशेषणम्। अतः विशेषणानि सामान्यतया पूर्वमेव भवितुम् अर्हति। आर्यभावपुरस्कृतः सः रामम् अयाचत्। रामस्य विशेषणानि सत्यपराक्रमं, महात्मानम् इति। तत्र रामः भ्राता अस्ति इति भ्रातरं रामम् अयाचत्। गत्वा त्वा प्रत्ययः, तु इति अव्ययम्। पुनः तृतीयं भवति अब्रवीत् इति। किं धर्मज्ञ त्वम् एव राजा असि इति सः, सः मीन्स् भरतः, रामं वचः अब्रवीत् इति अन्वयः। किं तत्र तात्पर्यं किम् इति पश्यामः। रामस्य सर्वदा सेवामेव कर्तुम् इच्छति भरतः। अतः सः राज्यं सर्वं, राज्यं किं कृतवान्, मह्यं राज्यं मास्तु इति निराकरणं कृत्वा सः यत्र रामः अस्ति तत्रैव अहं गच्छामि इति वनं गच्छति। कीदृशः सः सर्वगुण सद्गुणसम्पन्नः भरतः। रामस्य स्थानं चित्रकूटं गत्वा सः रामं नमस्कृत्य एवं अयाचत्, एवं प्रार्थयति। किं प्रार्थयति, भवान् धर्मज्ञः अस्ति, हे धर्मज्ञ, सर्वगुणसम्पन्नः, ज्येष्ठश्च असि। अत्र ज्येष्ठः इत्यनेन तत्र किं सर्वदा ज्येष्ठ अपत्यस्य किं भवति, राज्याभिषेकं क्रियते इति सामान्यनियमः सर्वेषु दृष्टः। सो तत्र भवान् एव तत्र राज्यभारे ज्येष्ठः इति कारणमपि एकं, भवान् एव तस्य उत्तराधिकारी अस्ति। अतः त्वमेव राजा असि इति रामम् उक्त्वा सः रामं पुनः चित्रकूटतः प्रत्यानेतुम् इच्छति। सः एवं बहुविधं वचनानि वदति। पुनः किं वदति इति पश्यामः। अत्र त्वमेव राजा असि इत्यत्र एकं, त्वं ज्येष्ठः इत्यपि, सर्वगुणसम्पन्नः, तत्र मम तथा सामर्थ्यं नास्ति, अहं तत्र उत्तराधिकारी भवितुं योग्यः नास्मि इति तत्र भरतस्य आशयः अस्ति। अग्रे किं वदति, रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः इति। अत्र पदविभागं पश्यामः। रामकृष्ण महोदय। नमो नमः। नमो नमः। रामः अपि परमोदारः सुमुखः सुमहायशाः न ऐच्छत् पितृ आदेशात् राज्यं रामः महाबलः। धन्यवादः। धन्यवादः। अत्र किम् अस्ति, रामः अपि, यत्र सन्धिः अस्ति तस्य विच्छेदः करणीयः। रामः अपि, रामोऽपि। एवमेव परमोदारः इत्यत्र अत्यन्तम् उदारः इति अर्थः। परम उदारः इत्यपि कर्तुं शक्नुमः। एवमेव ऐच्छत् न चैच्छत् इति अस्ति। तत्र न च ऐच्छत् इति भवति। एवमेव तत्र पितुरादेशात् राज्यम् इति पदम् अस्ति। अत्रापि सन्धिः अस्ति। अत्र विसर्गसन्धिः अस्ति। विसर्गसन्धिः पितुः आदेशात् इत्यत्र विसर्गसन्धिः, आदेशात् राज्यम् इत्यत्र
किं व्यञ्जनसन्धिः अस्ति। अतः तत्र इदानीं तत्र सन्धिः अस्ति इति ज्ञानं भवतु, परन्तु कथम् इत्यादिकम् अग्रे पश्यामः। रामः अपि परमोदारः सुमुखः सुमहायशाः न च ऐच्छत् पितुः आदेशात् राज्यं रामः महाबलः इति अस्ति। अत्र किं रामस्य विशेषणानि सन्ति। क्रमेण अन्वये पश्यामः कथम् इति। क्रियापदम् अत्र किम् अस्ति? श्रीलता भगिनी। क्रियापदम् ऐच्छत्। ऐच्छत् तत्र न इत्यपि योजयामः। ओके, न ऐच्छत्, सम्यक्। कः न इच्छत्? रामः। रामः नैच्छत्। कीदृशः रामः? परम उदारः सुमुखः सुमहायशाः। सुमहायशाः रामः, सम्यक्। महाबलः also is to the महाबलः अपि, सम्यक्। महाबलः रामः। किं नैच्छत्? राज्यं नैच्छत्, सम्यक्। कस्मात् नैच्छत्? पितुरादेशात्। पितुरादेशात् राज्यं नैच्छत्। तत्र विभागमपि कर्तुं शक्नुमः। वी कैन से टुगेदर आल्सो। पितुः आदेशात्, सम्यक्। धन्यवादः भगिनी। धन्यवादः। सो अत्र रामस्यैव विशेषणानि बहूनि सन्ति। परमोदारः, सुमुखः, सुमहायशाः, महाबलः इत्यादीनि रामस्य विशेषणानि। सः रामः किं राज्यं नैच्छत् इति। किमर्थम् अथवा किं नैच्छत्, राज्यं नैच्छत्? कस्मात्, पितुरादेशात् इति अस्ति। अतः कस्मात् नैच्छत्? पितुरादेशात्, पितुः आज्ञा अस्ति, अतः नैच्छत्। पितुरादेशात् राज्यं नैच्छत् इति। अत्र राज्यम् इत्यनेन आधिपत्यम्, उत्तराधिकारी पदं सः न ऐच्छत्। सम्पूर्णम् अन्वयं पश्यामः। परमोदारः सुमुखः सुमहायशाः महाबलः रामः अपि पितुः आदेशात् राज्यं न ऐच्छत्। तत्र श्लोके च इत्यपि अस्ति, एवमेव रामः अपि इत्यत्र किम् अस्ति। अतः अत्र रामः अपि इत्यत्र भरतः राज्यं न इच्छामि, राज्यं मास्तु इति आगतवान्। एवमेव रामः अपि पितुः आदेशाच्च इति, च इति अत्र आदेशात् च इति भवेत्। पितुः आदेशाच्च राज्यं न ऐच्छत्। रामः कीदृशः अस्ति? तत्र पूर्वं भरतः वदति किं राज्यं सर्वदा ज्येष्ठस्य एव भवेत् इति उक्तवान्। अतः परन्तु रामः किं करोति? न, अहं पितुरादेशात् राज्यं त्यक्तवान् अस्मि, अतः वनम् आगतवान्, अतः अहमपि राज्यं न इच्छामि। यदि भवान् मम अनुजः इति कृत्वा आगच्छामि तर्हि मया पितुः वचनं न पाल्यते इति भवति, अतः न, अहं न आगच्छामि इति वदति। एवम् उभावपि, भरतः अपि न इच्छति, रामः अपि न इच्छति। ईदृशसन्दर्भे किं करणीयम् इति न ज्ञायते, अतः सः न इच्छामि इत्येव वदति। तस्य परिहाररूपेण सः किं करोति इति चेत् अस्मिन् श्लोके उक्तमस्ति, पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः इति। अत्र पदविभागम् अन्नपूर्णा भगिनी। राम राम भगिनी। राम राम। पादुके
च अस्य राज्याय न्यासं दत्त्वा पुनः पुनः निर्वर्तयामास ततः भरतं भरताग्रजः। सम्यक् भगिनि। अत्र पादुके पादुका यत्र पादयोः धरामः पादुके पादुका पादुके इति द्विवचने अस्ति। पादुके च अस्य सवर्णदीर्घसन्धिः चास्य राज्याय राज्यनिमित्तं न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततः भरतं भरताग्रजः भरत अग्रजः भरताग्रजः सवर्णदीर्घसन्धिः। इदानीम् अन्वयं पश्यामः। अन्नपूर्णा भगिनी क्रियापदं किमस्ति अत्र? निवर्तयामास। निवर्तयामास। सम्यक्। कः निवर्तयामास? भरतं निवर्तयामास। कः? हू? रामं। सो कः इस् इन् प्रथमा विभक्ति। भरतः। भरताग्रजः। ओ भरताग्रजः। भरताग्रजः। हू इस् भरताग्रज? राम इस् भरताग्रज। सो कं निवर्तयामास? भरतं निवर्तयामास। सम्यक्। भरतं निवर्तयामास। किं कृत्वा निवर्तयामास? न्यासं दत्त्वा। न्यासं दत्त्वा। न्यासं मीन्स् प्रतिनिधिः तस्य रिप्रेजेंटेटिव् रूपेण किमपि एकं दत्त्वा न्यासं दत्त्वा। न्यासं के? राज्याय। नो, न्यासं के इति प्रश्नः अस्ति। व्हाट वास् द पादुके। सम्यक्। ओके ओके। पादुके। सप्तमी। नो, द्वितीया। पादुकः, If it is kasmin, then saptami. As lata shabda, lata late lataha. Paduke. पादुकः। Kim nimittam? Paduke dattavan. न्यासं के पादुके पादुका। ओके। No. किं? Why he gave his padukas? राज्याय। Rajyaya. Samyak. Kasya krute dattva. अस्य कृते। Asya. Samyak. Asya is refers to Bharata. भरत। Katham nivartayamasa. पुनः पुनः निवर्तयामास। पुनः पुनः निवर्तयामास। सम्यक्। धन्यवादः भगिनी। धन्यवादः भगिनी। सो अत्र पश्यामः चेत् अत्र रामः भरतः शिशुः यथा मातरं यत्किमपि अपेक्षितमस्ति चेत् कथं पीडयति तद्वत् भरतः रामं पीडयन् अस्ति। भवान् अयोध्याम् आगच्छतु आगच्छतु इति। तत्र पूर्वमेकम् उक्तवान्, भवान् ज्येष्ठः अस्ति, भवान् एव तस्य उत्तराधिकारी तत्र राज्यस्य उत्तराधिकारी भवितुम् अर्हः अस्ति इत्यादि वदति। अतः इतोपि किं किं बहुविधरूपेण भवान् आगच्छतु, भवतः विना अयोध्या इव न दृश्यते इत्यादिकं सः वदति। एवम् उक्ते सति किम् अभवत्? रामः किं करोति? यदि एषः अपि अत्रैव वने भवति तर्हि अयोध्यायाः रक्षणं केन करणीयम् इति अयोध्यायाः हितं विचिन्त्य सः रामः किं करोति? स्वपादुकाः स्वस्य पादुके ददाति। कः ददाति अत्र? भरताग्रजः। भरताग्रजः रामः भरतं न्यासं पादुके किं रूपेण ददाति? स्वस्य प्रतिनिधिरूपेण। अहं तु न आगच्छामि, मम प्रतिनिधिरूपेण पादुके नयतु इति स्वस्य प्रतिनिधिरूपेण न्यासं ददाति। न्यासं प्रतिनिधित्वं।
किं निमित्तं राज्याय राज्यस्य निमित्तं राज्याय कस्य कृते दत्वा. So usually whenever the da dhatu is there, then sampradane chaturthi, we know that whenever we use da dhatu, then the karta should be in some chaturthi vibhakti form should be there. Kasya krite athava danam दान स्वीकर्ता कः भवति सः चतुर्थी विभक्तिः तस्य भवति. अतः अत्र दत्वा इति अस्ति, परन्तु only we can see the राज्याय is in चतुर्थी विभक्ति. परन्तु यदा षष्ठी विभक्तौ भवति तदानीं कृते इति प्रयोगः अपि भवति. So if we see धनिकः अस्तु माता पुत्राय फलं ददाति. If we see the sentence माता पुत्राय फलं ददाति, so here ददाति is who gives, माता. कस्य कृते ददाति, the who is the taker of that fruit. So the दान स्वीकर्ता is in चतुर्थी विभक्ति. So पुत्राय इति भवति. पुत्राय फलं ददाति. एतद् वाक्यमेव वयं षष्ठी विभक्तिम् उपयोगं कुर्मः चेत् माता पुत्रस्य कृते फलं ददाति इति भवति. यदा षष्ठी विभक्तिः भवति तदानीं पुत्रस्य कृते इति योजनीयं. So in the same way here पादुके च अस्य इत्यत्र अस्य is refers to भरत. भरतस्य कृते दत्वा निवर्तयामास. कथं निवर्तयामास, पुनः पुनः सः पादुकां प्राप्य अपि भरतः न गच्छामि इति किञ्चित् दूरं गच्छति, पुनः प्रत्यागच्छति, किञ्चित् दूरं गच्छति, प्रत्यागच्छति. अतः पुनः पुनः सः भरतं निवर्तयामास इति सम्पूर्णम् अन्वयं पश्यामः. कुतः निवर्तयामास, चित्रकूटतः. ततो निवर्तयामास ततः इति अस्ति, चित्रकूटतः इति. ततः चित्रकूटतः भरताग्रजः अस्य राज्याय पादुके न्यासं दत्वा भरतं पुनः पुनः निवर्तयामास इति अन्वयः. तत्र तात्पर्यम् एवमस्ति. भरतः किं राज्यभारं न इच्छति. रामः अपि अयोध्यां पुनः प्रति न अयोध्यां प्रति पुनः न आगच्छति. अतः अयोध्यायाः हितदृष्ट्या सः रामः किं करोति, स्वस्य पादुकाद्वयमपि भरतस्य कृते ददाति. एवं पादुकाद्वयं प्राप्यापि भरतः ततः चित्रकूटतः न गच्छति. अतः रामः तं वारं वारं गच्छतु, राज्यभारं करोतु, प्रजानां संरक्षणं करोतु इति पुनः पुनः तं चित्रकूटतः निवर्तयति, प्रेषयति इति अर्थः. ततः सः किं करोति, चित्रकूटतः रामः प्रेषितवान्. ततः किं करोति, सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया इति अन्वयं पदविभागं पश्यामः. सः कामम् अनवाप्य एव रामपादौ उपस्पृशन् नन्दिग्रामे अकरोत् राज्यं रामागमनकाङ्क्षया इति अस्ति.
अत्र कामम् अनवाप्य, तत्र मकार अकारयोः मेलनेन म इति भवति, अतः कामम् अनवाप्य एव। अत्र वृद्धिसन्धिः, रामपादा उपस्पृशन् अयादिसन्धिः, उपस्पृशन् इति शत्रुप्रत्ययः। एवमेव अकरोत् इति क्रियापदं रामागमनकाङ्क्षया, नन्दिग्रामे करोत्, नन्दिग्रामे अकरोत् पूर्वरूपसन्धिः, रामागमनकाङ्क्षया, राम आगमनकाङ्क्षया, रामागमन इत्यत्र सवर्णदीर्घसन्धिः। सो अत्र क्रियापदं किम् अस्ति, व्हाट इस् द वर्ब हियर इस् अकरोत्, अकरोत् कृतवान्, कः अकरोत्, सः अकरोत्, सः इस् भरत, सः भरतः अकरोत्, कीदृशः सः, कीदृशः उपस्पृशन्, सो द शत्रुप्रत्यय प्रथमा विभक्ति उपस्पृशन्, सो उपस्पृशन् नमस्कुर्वन् इति अर्थः। उपस्पृशन्, कौ उपस्पृशन्, कौ उपस्पृशन्, रामपादौ उपस्पृशन्, किं कृत्वा उपस्पृशन्, किं कृत्वा, कामम् अनवाप्य, सो किं कृत्वा इति अस्ति, अतः अत्र लेबन्ताव्ययं किमस्ति, अनवाप्य इति अस्ति, कामम् अनवाप्य, अनवाप्य इत्युक्ते अप्राप्य इति अर्थः। कीदृशं कामम् आसीत्, रामः, रामं पुनः अहम् अयोध्यां प्रति आनयेयम् इति भरतस्य आशा, इच्छा आसीत्, कामम् अनवाप्य, परन्तु अनवाप्य सा इच्छा न पूरिता, ताम् इच्छाम् अप्राप्य किम् अकरोत् सः, राज्यम् अकरोत्, राज्यभारं पश्यति, कुत्र पश्यति, नन्दिग्रामे, राज्यं कुत्र करोति, नन्दिग्रामे सः राज्यम् अकरोत्। पश्यन्तु, अत्र अयोध्यां प्रति सः न गतवान् भरतः, नन्दिग्रामं गत्वा तत्र राज्यम् अकरोत्। कथम् अकरोत्, कथम् अकरोत्, रामागमनकाङ्क्षया, रामः पुनः आगच्छति इति इच्छां संस्थाप्य, इति इच्छया सः राज्यं, नन्दिग्रामे राज्यम् अकरोत् इति सम्पूर्णम् अन्वयं पश्यामः। सः कामम् अनवाप्य एव रामपादौ उपस्पृशन् रामागमनकाङ्क्षया नन्दिग्रामे राज्यम् अकरोत् इति। अत्र तात्पर्यम् एवं भवति, यद्यपि पादुकाद्वयं प्राप्तवान्, पादुकाद्वयं प्राप्य सः भरतः रामः न आगतवान् इति खिन्नः, रामं पुनः आनेतव्यम् इति इच्छया सः वनं गतवान्, परन्तु तत् कार्यं न सिद्धम् इति खिन्नः सः रामपादुकां तस्य प्रतिनिधिरूपेण प्राप्तवान्। पादुकाद्वयं प्राप्य पुनः अग्रजं नमस्कृत्य राज्यभारार्थम् आशीर्वादं सम्प्राप्य सः नन्दिग्रामं गच्छति, सः साक्षात् नन्दिग्रामं गच्छति। नन्दिग्रामे स्थित्वा सः राज्यं सर्वं राज्यस्य निरीक्षां करोति, राज्यभारं करोति इति अर्थः। अत्र नन्दिग्रामे किमर्थं सः वासं कृतवान् इति चेत्, यथा रामः वनवासे कष्टम् इत्यादिकम् अनुभवति, सः यदि कष्टम् अनुभवति, मया अयोध्यायां कथं सुखम् अनुभोक्तुम् अहं शक्नोमि इति सः विचिन्त्य, सः अपि
नन्दिग्रामे एकं वासार्थम् एकं कुटीरम् इत्यादिकं निर्माय सिंहासने रामस्य पादुकाः संस्थाप्य सः अयोध्यायाः राज्यभारम् अकरोत् इति। एवं ततः किं भवति? गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रः दण्डकान् प्रविवेशः इति। अत्र पदविभागः गते तु भरते श्रीमान् सत्यसन्धः जितेन्द्रियः रामः तु पुनः आलक्ष्य नागरस्य जनस्य च तत्र आगमनम् एकाग्रः दण्डकान् प्रविवेशः। अत्र तु च ह इत्यादीनि अव्ययानि। सो अत्र रामस्य विशेषणानि भवन्ति सत्यसन्धः जितेन्द्रियः इति, श्रीमान् इत्यपि। किम् अन्वयार्थं पश्यामः। क्रियापदं प्रविवेश, प्रविष्टवान् इति अर्थः। कः प्रविवेश? रामः प्रविवेश, रामः प्रविवेशः, प्रविवेश। कीदृशः रामः? कीदृशः रामः? श्रीमान् सत्यसन्धः जितेन्द्रियः रामः। श्रीमान् श्रीसम्पन्नः, सत्यसन्धः सदा सत्यमेव सन्मार्गे सत्यवचनम् एव यः तस्मिन् मार्गे अस्ति, सन्मार्गे अस्ति। जितेन्द्रियः यः इन्द्रियाणां निग्रहं साधितवान् अस्ति, जितेन्द्रियः। पुनः एकाग्रः, एकाग्रः कान् प्रविवेश? दण्डकान्, दण्डकान् इति अस्ति। दण्डका मीन्स् दण्डकारण्य, दण्डकारण्यं प्रविवेश, दण्डकान् प्रविवेश। कदा प्रविवेश? गते तु भरते, भरते गते रामः दण्डकान् प्रविवेश। अत्र विशिष्टप्रयोगः गते, भरते गते इत्यादि, भरतस्य गमनात् परम् इति अर्थः। किं कृत्वा प्रविवेश? अत्र आलक्ष्य इति ल्यबन्ताव्ययम् अस्ति, अतः किं कृत्वा प्रविवेश? पुनः आगमनम् आलक्ष्य, तत्रागमनं, तत्र आगमनम् इति अस्ति। पुनः आगमनम् आलक्ष्य। केषाम् आगमनम् इति चेत् आलक्ष्य, शङ्कयित्वा, आशङ्क्य इति अर्थः। कस्य आगमनम् आलक्ष्य? नागरस्य जनस्य च, नागरस्य जनस्य च आगमनम् आलक्ष्य। कुत्र पुनरागमनम् आलक्ष्य? तत्र इति, तत्र इत्युक्ते चित्रकूटं प्रति। किं भवति सामान्यतया? यदा एकवारम् अत्र कोऽपि वासं करोति इति चेत् पुनः पुनः जनाः आगत्य पश्यन्ति, अतः एतादृशम् आलक्ष्य रामः दण्डकान् प्रविवेश, दण्डकारण्यं गतवान्। अन्वयं पश्यामः। भरते गते तु श्रीमान् सत्यसन्धः जितेन्द्रियः एकाग्रः रामः नागरस्य जनस्य च तत्र पुनः आगमनम् आलक्ष्य दण्डकान् प्रविवेश। तात्पर्यं किं? भरतम् इदानीं प्रेषितवान्, भरतेन सह पुरजनान् अपि प्रेषितवान्। तस्य गमनात् परं सः जितेन्द्रियः रामः अयोध्यावासिनः पुनः चित्रकूटं प्रति आगच्छेयुः इति शङ्कां कृत्वा सः किं करोति? दण्डकारण्यं गच्छति।
दण्डकारण्यं कैः सह गच्छति सा सीतालक्ष्मणाभ्यां सह दण्डकारण्यं गच्छति। यदि पुरजनैः दूरं गम्यते तर्हि ते पुनः तत्र रामम् अन्विष्य न आगच्छन्ति, इत्युक्ते माम् अन्विष्य न आगच्छन्ति इति रामः एवम् आलोचनां कृत्वा सः दण्डकारण्यं प्रविष्टवान्। एतावता अस्मिन् वर्गे सुहृत् आत्मन् गुणिन् शब्दानां रूपाणि ज्ञातवन्तः। एवमेव त्रयाणां पाठानां अन्वयक्रमं दृष्टवन्तः। तर्हि गृहकार्यं किमस्ति? शब्दरूपाणाम् अभ्यासः करणीयः। एवमेव तत्र गतपर्याये किमुक्तं? व्याकरणविशेषः इति किञ्चित् अस्माभिः ज्ञातः। तत्र प्रथमश्लोकतः प्रथमाविभक्तौ एवमेव सप्तविभक्तिषु क्रियापदं किम् अस्ति, त्वा तुमुन् किम् अस्ति इति एकम् आवलिं कुर्मः, अभ्यासं कुर्मः, अस्माकमेव उपयोगः भवति। यदि प्रश्नाः सन्ति चेत् प्रश्नानाम् अवकाशः। तत्र वह्निः इति बहुधा प्रयोगः श्रूयते। द प्रनौन्सियेशन् आफ् वह्नि, तत्र वह्नि इत्यपि वदन्ति, वह्नि इत्यपि वदन्ति। तत्र प्रनौन्सियेशन् दृष्ट्या वह्निः इति शुद्धमिति भाति। तत्र व्याकरणदृष्ट्या अपि द्रष्टव्यं तत्र कथम् इत्यादि। when we do अन्वय, we have to mention all the words are present in the shloka. So we have to add the twa pratyaya, whatever it is, we have to add. So because the twa pratyayantas, the bhuta kridantas are taken as secondary verb, so we have to add those. Yes, these are all from the lessons itself. You can see in the textbooks. So whatever today we have learnt is from 7th to 9th chapter. So it is in section 8, I think. Anvayakramaha. Anvayakramaha is in section 8. There you can see, Bhagini. Her, the meaning of her is her iti avyayam, tasya ayameva arthaha iti nasti, kadachit padapooranartham छन्दो भङ्गः भवति इति यत्र भवति तत्र पादपूरणार्थं एतादृश एकाक्षरं यद् भवति तस्य उपयोगः क्रियते। तत्र अन्ये प्रश्नाः न सन्ति। तत्र हकारः, हकारस्य अनन्तरं यदा वर्गीयव्यञ्जनानि भवन्ति तस्य उच्चारणं, how we have to pronounce those words, that we will discuss in the next class. प्रश्नाः न सन्ति इति मन्ये। तर्हि समापयामः, पुनः अग्रिमसप्ताहे मिलामः। धन्यवादः। राम राम राम।